ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरिवन्तो स्तूयमानोऽप्यगुणो विभ्रविजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्तप्रकरणं पठन्तः स्मः। तिङन्तप्रकरणस्य अवान्तरप्रकरणं तनादिप्रकरणम् इति अस्माकं गतपाठे सम्पन्नतां गतम्। अस्य तनादिप्रकरणस्य अन्तिमः तृतीयः पाठः अस्माकं क्रमे गतपाठः प्रवृत्तः अभूत्। अत्र तावत् सुट्कात् पूर्वः इत्यत्र कात् पूर्वः इत्येतस्य कर्तव्यस्य अपेक्षा नास्ति इति विगतपाठे यः विचारः पठ्यमानः आसीत् तस्यैव इतोपि विचारान्तरैः पोषणं ग्रन्थकारेण कृतम्। तत्र मूले उक्तं सञ्चस्कार कात् पूर्वः इत्यादि भाष्यप्रत्याख्यातं। तथा हि पूर्वं धातुपसर्गेण युज्यते, धातुरुपसर्गेण युज्यते अन्तरङ्गत्वात् सुटुः ततोद्युक्तम्। एवञ्च ऋतश्च संयोगादेर्गुणः सञ्चस्करतुः कृसृभृभृ सूत्रे ऋतो भारद्वाजसि इति सूत्रे च क्रियोऽसुट् इति वक्तव्यं। तेन ससुट्कात् परस्येट् सञ्चस्करिथ। नाम वस्तुतः तत्र अनिट्कत्वमेव अस्माभिः पठितं, परन्तु तत्र सेट्कत्वमपि ज्ञातम्। एवञ्च गुणोर्धसंयोगाद्योः इति सूत्रे नित्यं छन्दसि इति सूत्रात् नित्यम् इत्यनुवर्तते। नित्यं यः संयोगादिः तस्य इति अर्थात् सुटिगुणः न संस्क्रियात्। ऋतश्च संयोगादेः इति लिङ्सिचोर्नेट् एकाच उपदेशे इति सूत्रात् उपदेशे इत्यनुवर्ते। उपदेशे यः संयोगादिः इति व्याख्यानात्। अतः संस्कृशिष्ट संस्कृशाताम् इत्यादीनि उदाहरणानि अपि दृष्टानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। नन्वाशिर्लिङि संस्क्रियादित्यत्र गुणोर्धसंयोगाद्योः इति गुणः कुतो न इत्यत आह गुणोर्धि इत्यादि। ननुदङि संस्कृशिष्ट इति लिङि समस्कृतसंस्कृशाताम् इति लुङि च ऋतश्च संयोगादेः इति इटुकुतो न इत्यत आह ऋतश्चेत्यादि इति एतावत् पर्यन्तश्च व्याख्यागतः पाठः गते पाठे अस्माकं क्रमे गते पाठे अस्माभिः पठितः। अयञ्च तनादि गणः सम्पन्नतां गतः। अधुना वयम् अग्रिमं प्रकरणम् आरभामहे। अग्रिमं प्रकरणं मूले अथ तिङन्ते क्रयादिप्रकरणम् इत्युक्त्वा आरब्धं वर्तते। तत्र व्याख्याता कथयति अथ श्नाविकरणधातवो निरूप्यन्ते। श्नाविकरणाः ये भवन्ति धातवः तेषां निरूपणम् अधुना क्रियते इति। अत्र श्ना इति विकरणप्रत्ययो भवति, अतः तस्य न इति अवशिष्यते। शकारस्य तु इति संज्ञत्वात् लोपः भवति। डुक्रीति मूले डुक्रीयद्रव्यविनिमये इत्यस्ति धातुः। एवं खलु। तत्र द्रव्याणां विनिमयः नाम परिवर्तनविशेषः। अहं किमपि भवतः कृते ददामि, भवान् मह्यं तत्स्थाने किमपि यच्छति। एतादृशद्रव्यविनिमयव्यवहारार्थे अयं डुक्रीयकरणे इति धातुः तत्र प्रयुज्यते। समीचीनम्। तत्र कथयति व्याख्याता कथयति सूत्रं न विकरणप्रत्ययविधायकं सूत्रं पठ्यते मूले अपि व्याख्यायामपि।
क्रियादिभ्यश्ना इत्यस्ति। तत्र क्री आदिः येषां ते क्रियादयः तेभ्यः क्रियादिभ्यः पञ्चमी विभक्तेः बहुवचनं भवति। स्ना इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। द्विपदे अस्मिन् सूत्रे भवतः प्रकृते कर्तरि शप् इत्यतः कर्तरित्यनुवर्तते, सार्वधातुके यक् इत्यतः सार्वधातुके इति च अनुवर्तते। प्रत्ययः परश्च इति च अधिकारः अत्र अस्त्येव। तार्तीकम् इदं सूत्रं नाम तृतीयाध्यायस्थम्। अतएव तत्र कथयति खलु प्रत्यया अधकथ्यन्ते तृतीयाध्यायगोचराः। मुख्यतया तु तृतीयाध्यायस्थाः प्रत्ययाः अत्र उच्यमानाः सन्ति, एवं खलु। अपि च डुक्रीय द्रव्यविनिमये इति धातोः आरम्भात् अस्य क्रियादिप्रकरणस्य प्रथमस्य पाठस्यापि आरम्भः अस्माकं क्रमे भवति। अस्तु, तत्र सूत्रार्थः मूले स्पष्टत्वात् नोक्तः। व्याख्याता कथयति कर्तृर्थे सार्वधातुके परे क्रियादिभ्यः श्ना प्रत्ययः स्यात् स्वार्थे इत्यर्थः। एवं खलु यत्र यत्र शपः विषयः अस्ति तत्र तत्र शपं प्रबाध्य अयं श्ना प्रवर्तते, तदेव कथयति शपोपवादः। यतोहि शपः यानि निमित्तानि सम्भवन्ति तानि सर्वाणि अपि यत्र भवन्ति वा न वा, तथापि तं शपं प्रबाध्य अत्र अयं श्ना तत्र प्रवर्तते इति। अस्तु, क्रीणाति लटि प्रथमपुरुषस्य एकवचनस्य इदं रूपं भवति। किं क्रीणाति। अपि च डुक्रीय इति खलु उच्यते। ञित् अस्ति अयं धातुः, एवं खलु। ञित्वात् उभयपदी अयं धातु, उभयपदित्वं धातोः अस्य वर्तते। प्रायः वयं धूञ्यकम्पने इति धातुं यावत् प्रायः अहं चिन्तयामि अग्रे सर्वेपि धातवः ञितः एव पठिष्यन्ते। ञितः सन्ति चेत् तर्हि स्वरितञ्ञितः कर्तृभिप्राये क्रियाफले इत्यनेन उभयपदित्वम् अपि अस्माभिः अवगन्तव्यमेव। सम्यक् भवतु। क्रीणादि व्याख्याता कथयति श्नाप्रत्ययस्य अपिसार्वधातुकत्वेन ङित्वात् ईकारस्य न गुणः इति भावः। अग्रेपि सर्वत्र इदम् अवधेयं वा न वा इति विशेषः अस्ति। ततः अग्रे सूत्रं वर्तते नैव क्रीणाति इति रूपं तु सिद्धम्। णत्वं भवति, एवं खलु। क्रीणाति इति जायते किल, तत्र यः नकारः वर्तते तस्य नकारस्य स्थाने अट्कुवाङ्मं व्यवायेऽपि इत्यनेन सूत्रेण णकारः भवति। अतः क्रीणाति इति तत्र रूपम् अवगन्तव्यं सम्यक् इत्यस्ति। ततः कथयति ईहल्यघोः इति ईत्वं भवति हलिपरतः अघोः इत्यपि स्मर्तव्यं। सूत्रं पूर्वं सुष्ठु पठितमस्ति। पठितम् एव किल, सत्यं पठितमस्ति सम्यक्। कथयति हलादौ ङिति सार्वधातुके ईत्वमिति भावः। तर्हि ईत्वे सति किमायातं श्ना इत्यस्य यः न तत्र यः आ तस्य ईत्वं ईतः ईतस् णत्वं क्रीणीतस् सस्यरुत्तविसर्गे सति क्रीणीतः इति रूपं तत्र सिद्धं भवति सम्यक्। ततः
बहुवचने क्रीणन्ति इति रूपं साधनीयं। तत्र केचन सिद्धान्ताः अपि उच्यमानाः वर्तन्ते। कथमिति व्याख्यातारं पश्यामः। क्रीणाझि इति स्थिते ईहल्यघोः इति ईत्वमाशङ्क्याः ईत्वात् पूर्वमिति नित्यत्वात् इति मूले पश्यन्तु। ईत्वात् पूर्वं झेरन्तादेशः परत्वान् नित्यत्वात् अन्तरङ्गत्वात् च परत्वमपि अस्ति, नित्यत्वमपि अस्ति, अन्तरङ्गत्वमपि अस्ति। तद् कथयति व्याख्याता। अकृते कृते च ईत्वे अन्तादेशस्य प्रवृत्तेरिति भावः। अन्तादेशः यदि कृतः तर्हि तु ईहल्यगोः इत्यस्य निमित्तविघातः भवति। नाम अस्य अपेक्षितानि निमित्तानि न लभ्यन्ते, अतः ईत्वमपि न भवति इति भावः। सम्यक् कथयति एवं झस्य इति आम् कथयति मूले दिप्तस्थीसिप्तस्थ त आताञ्झ नाम आत्मनेपदपक्षे अपि एवं झस्य अद्भावः ततः श्नाभ्यस्तयोरातः इति आलोपः। कथयति क्रीणा झ इति स्थिते आत्मनेपदेषु अनतः इत्यदादेशोऽपि ईत्वात् पूर्वमित्यर्थः। तत इति मूले उक्तं खलु किम् ततः श्नाभ्यस्तयोरातः इत्यल्लोपः। तत्र कथयति व्याख्यातः अन्तादेशात् अदादेशात् च पश्चात् इत्यर्थः। अजादोङ् सार्वधातुके श्नाप्रत्ययस्य आल्लोपः खलु। अस्तु तर्हि परस्मैपदे आदौ रूपाणि वदामः। क्रीणाति क्रीणीतः क्रीणन्ति क्रीणासि क्रीणीतः क्रीणीथ क्रीणामि क्रीणीवः क्रीणीमः इमानि रूपाणि भवन्ति। ततः अग्रे कथयति भारद्वाजनियमात् थलिवेट् इति मत्वा आह चिक्रयिथ। अस्तु अयं तु तत्र गतः लिटि प्रविष्टः। वयम् आत्मनेपदपक्षे अपि रूपाणि कथयामः खलु। मूले तत्र क्रीणीते क्रीणाते क्रीणते इत्यादीनि रूपाणि दत्तानि सन्ति। तानि रूपाणि अपि वदामः आत्मनेपदपक्षे। क्रीणीते क्रीणाते क्रीणते क्रीणीषे क्रीणाथे क्रीणीध्वे क्रीणे क्रीणीवहे क्रीणीमहे इति इमानि रूपाणि अत्र भवन्ति। सम्यक्। लिटि प्रथमपुरुषस्य एकवचनस्य रूपं मूले दृश्यते चिकाय एवं खलु। द्विवचने चिक्रियतुः इयङादेशः भविष्यति खलु। मध्यमपुरुषस्य एकवचने विकल्पेन कथयति चिक्रियिथ चिक्रेथ। तत्र व्याख्याता कथयति कथम् इटत्र सम्भवति इति। कथयति भारद्वाजनियमात् थलिवेडिति मत्वा आह चिक्रियिथ चिक्रेथ खलु। तर्हि द्विवचने नाम मध्यमपुरुषस्य द्विवचने चिक्रियथुः चिक्रिय, उत्तमपुरुषे चिक्राय चिक्रय उत्तमो वा। सम्यक्। द्विवचनस्य रूपं मूले दत्तमस्ति चिक्रियिव। व्याख्याता कथयति क्रादिनियमादिति भावः एवं खलु। चिक्रियिव बहुवचने चिक्रियिम। ततः आत्मनेपदपक्षे चिक्रिये चिक्रियाते चिक्रियिरे चिक्रियिषे चिक्रियाथे चिक्रियिट्फे चिक्रियिध्वे चिक्रिये चिक्रियिवहे चिक्रियिमहे इति इमानि रूपाणि भवन्ति। ततः अग्रे लृट् लकारः भवति। नैव लुट् लुट् भवति खलु लिटः अनन्तरं। तस्य मूले एकं रूपं दृश्यते क्रेता। क्रेता क्रेतारौ क्रेतारः क्रेतासि क्रेतास्थः क्रेतास्थः क्रेतास्मि क्रेतास्वः क्रेतास्मः। आत्मनेपदपक्षे क्रेता क्रेतारौ क्रेतारः क्रेतासे क्रेतासाथे क्रेताद्वे क्रेताहे क्रेतास्वहे क्रेतास्महे इति इमानि रूपाणि भवन्ति। लृटः एकं रूपं मूले दत्तं दृश्यते क्रेष्यति क्रेष्यति क्रेष्यतः क्रेष्यन्ति क्रेष्यसि क्रेष्यत्थः क्रेष्यथ
क्रेष्यामि, क्रेष्यावः, क्रेष्यामः। आत्मनेपदपक्षे क्रेष्यते, क्रेष्येते, क्रेष्यन्ते, क्रेष्यसे, क्रेष्येथे, क्रेष्यध्वे, क्रेष्ये, क्रेष्यावहे, क्रेष्यामहे इति इमानि च रूपाणि भवन्ति। ततः लोट् लकारे मूले नोक्तानि रूपाणि व्याख्याता कथयति क्रीणातु, क्रीणीः इति परस्मैपदे एव रूपद्वयं कथयति। अस्तु, रूपाणि वदामः। क्रीणातु, क्रीणातु, क्रीणीतात्, क्रीणीतां, क्रीणन्तु, क्रीणीः व्याख्यात्र उक्तं खलु क्रीणीः, क्रीणीतात्, क्रीणितं, क्रीणिता, क्रीणानि, क्रीणाव, क्रीणाम। आत्मनेपदपक्षे क्रीणीतां, क्रीणातां, क्रीणतां, क्रीणीष्व, क्रीणाथां, क्रीणीध्वं, क्रीणै, क्रीणावहै, क्रीणामहै एवं खलु। ततः लङ्लकारः भवति। लङि अपि मूले रूपं न उक्तं, व्याख्याता कथयन्नस्ति अक्रीणात्, अक्रीणीत् एवं खलु। अतः परस्मैपदपक्षे अक्रीणात्, अक्रीणीतम्, अक्रीणीताम्, अक्रीणन्, अक्रीणाः, अक्रीणीतम्, अक्रीणीत, अक्रीणाम्, अक्रीणीव, अक्रीणीम। आत्मनेपदपक्षे अक्रीणीत, अक्रीणाताम्, अक्रीणत, अक्रीणीथाः, अक्रीणाथाम्, अक्रीणीध्वम्, अक्रीणिवहि, अक्रीणिमहि इति इमानि रूपाणि भवन्ति। समीचीनं। ततः अग्रे विधिलिङ्लकारो भवति। विधिलिङ्लकारस्य परस्मैपदे क्रीणीयात् मूले विधिलिङ्लकारस्यापि रूपाणि दत्तानि सन्ति। व्याख्यात्रा दत्तमस्ति एकं रूपं क्रीणीयात्, क्रीणीत इति अग्रे अपरमपि रूपं कथयन्नस्ति। अस्तु, क्रीणीयात्, क्रीणीयातां, क्रीणीयुः, क्रीणीयाः, क्रीणीयातं, क्रीणीयात, क्रीणीयां, क्रीणीयाव, क्रीणीयाम। आत्मनेपदपक्षे क्रीणीत इति कथयति व्याख्याता। तत्र रूपाणि कथं क्रीणीत, क्रीणीयातां, क्रीणीरं, क्रीणीथाः, क्रीणीयाथां, क्रीणीध्वं, क्रीणीया, क्रीणीवहि, क्रीणीमहि। सम्यक्। ततः आशीर्लिङ्गः एकं क्रियापदं मूले दृश्यते क्रीयात् इति। एवं खलु। तत्र क्रियात्, क्रियास्तां, क्रियासुः, क्रियाः, क्रियास्तं, क्रियास्त, क्रियासं, क्रियास्व, क्रियास्म। आत्मनेपदपक्षे क्रेषीष्ट, क्रेषीयास्तां, क्रेषीरन्, क्रेषीष्ठाः, क्रेषीयास्थां, क्रेषीध्वं, क्रेषीय, क्रेषीवहि, क्रेषीमहि। ततः लुङि परस्मैपदस्य रूपं दत्तमस्ति मूले नैव आशीर्लिङ्गि अपि वक्तव्यानि खलु। आशीर्लिङ्गि आत्मनेपदपक्षे सत्यं क्रेषीष्ट, क्रेषीयास्तां, क्रेषीरन्, क्रेषीष्ठाः, क्रेषीयास्थां, क्रेषीध्वं, क्रेषीय, क्रेषीवहि, क्रेषीमहि। अधुना लुङ् अस्ति, तस्य रूपं मूले दृश्यते। परस्मैपदपक्षे अक्रैष्ट, आत्मनेपदपक्षे अक्रेष्ट। अस्तु, परस्मैपदपक्षे आदौ रूपाणि वदामः। अक्रैषीत्, अक्रैष्टाम्, अक्रैषुः, अक्रैषीः, अक्रैष्टम्, अक्रैष्ट, अक्रैषम्, अक्रैष्व, अक्रैष्म। लुङः पक्षे अक्रेष्ट, अक्रेषाताम्, अक्रेषत, अक्रेष्ठाः, अक्रेषाथाम्, अक्रेध्वम्, अक्रेषि, अक्रेष्वहि, अक्रेष्महि। लृङि परस्मैपदपक्षे अक्रेष्यत्, अक्रेष्यताम्, अक्रेष्यन्, अक्रेष्यः, अक्रेष्यतम्, अक्रेष्यत, अक्रेष्यम्, अक्रेष्याव, अक्रेष्याम।
आत्मनेपदपक्षे अक्रेष्यत अक्रेष्येताम् अक्रेष्यन्त अक्रेष्यथाः अक्रेष्येथाम् अक्रेष्यध्वम् अक्रेष्ये अक्रेष्यावहे अक्रेष्यावहि अक्रेष्यामहि इति इमानि रूपाणि भवन्ति। सम्यक्। तदनन्तरम् अग्रिमः धातुः भवति प्रियतर्पणे कान्तौ च कान्तिः कामना नाम इच्छा। अत्र व्याख्यात्रा न किमपि उच्यमानमस्ति। अस्तु, तर्हि मूले प्रीणाति प्रीणीते इति रूपद्वयं दत्तमस्ति। अन्यानि तु रूपाणि अस्माभिरेव वक्तव्यानि सन्ति। अस्तु, आदौ लटिपरस्मैपदे रूपाणि कथयामः। तत्र प्रीणाति प्रीणीतः प्रीणन्ति प्रीणासि प्रीणीथः प्रीणीथ प्रीणामि प्रीणावः प्रीणीवः प्रीणीमः। आत्मनेपदपक्षे प्रीणीते प्रीणाते प्रीणते प्रीणीषे प्रीणाथे प्रीणध्वे प्रीणे प्रीणीवहे प्रीणीमहे। ततः लिटि परस्मैपदे पिप्राय पिप्रियतुः पिप्रियुः पिप्रेथ पिप्रयिथ पिप्रियथुः पिप्रिया पिप्राय पिप्रय पिप्रियिव पिप्रियिम। आत्मनेपदपक्षे पिप्रिये पिप्रियाते पिप्रियिरे पिप्रियिरे मध्यमपुरुषे पिप्रीयिषे पिप्रियाथे पिप्रियिठे पिप्रीयिषे पिप्रियिवहे पिप्रियिमहे। तदनन्तरं लुट्। तत्रापि परस्मैपदपक्षे प्रेता प्रेतारौ प्रेतारः प्रेतासि प्रेतास्थः प्रेतास्थः प्रेतास्मि प्रेतास्वः प्रेतास्मः। आत्मनेपदपक्षे प्रेता प्रेतारौ प्रेतारः प्रेतासे प्रेतासाथे प्रेताध्वे प्रेताहे प्रेतास्वहे प्रेतास्महे। ततः लृटि परस्मैपदे प्रेष्यति प्रेष्यतः प्रेष्यन्ति प्रेष्यसि प्रेष्यथः प्रेष्यथः प्रेष्यामि प्रेष्यावः प्रेष्यामः। आत्मनेपदपक्षे प्रेष्यते प्रेष्येते प्रेष्यन्ते प्रेष्यसे प्रेष्येथे प्रेष्यध्वे प्रेष्ये प्रेष्यावहे प्रेष्यामहे। ततः लोटि परस्मैपदे प्रीणातु प्रीणीतात् प्रीणीतां प्रीणन्तु प्रीणीः प्रीणीतात् प्रीणीतं प्रीणीत प्रीणानि प्रीणाव प्रीणाम। आत्मनेपदपक्षे प्रीणीतां प्रीणात नैव प्रीणीतां प्रीणातां प्रीणतां प्रीणीष्व प्रीणीथां प्रीणाथां प्रीणिध्वं प्रीणयि प्रीणावहै प्रीणामहै। ततः परस्मैपदपक्षे लङि। अस्तु, लङ्लकारः अधुना आरभ्यते। अप्रीणात् अप्रीणीताम् अप्रीणन् अप्रीणाः अप्रीणीतम् अप्रीणीत अप्रीणाम् अप्रीणीव अप्रीणीम। आत्मनेपदपक्षे अप्रीणीत अप्रीणी अप्रीणाताम् अप्रीणत अप्रीणीथाः अप्रीणाथाम् अप्रीणीध्वम् अप्रीणि अप्रीणिवहि अप्रीणीमहि अप्रीणीवहि अप्रीणीमहि। ततः विधिलिङ्लकारो भवति। तस्य परस्मैपदपक्षे प्रीणीयात् प्रीणीयातां प्रीणीयुः प्रीणीयाः प्रीणीयात प्रीणीयातं प्रीणीयात प्रीणीयां प्रीणीयाव प्रीणीयाम। ततः आत्मनेपदपक्षे प्रीणीत प्रीणीयातां प्रीणीरन् प्रीणीथाः प्रीणीयाथां प्रीणीध्वं प्रीणीया प्रीणीवहि प्रीणीमहि। ततः आशीलिङ्गि परस्मैपदपक्षे प्रियात् प्रियास्तां प्रियासुः प्रियाः प्रियास्तं प्रियास्त प्रियासं प्रियास्व प्रियास्म। आत्मनेपदपक्षे प्रेषीष्ट प्रेषीयास्तां प्रेषीरन् प्रेषीष्ठाः प्रेषीयास्थां प्रेषीध्वं प्रेषीय प्रेषीवहि प्रेषीमहि। लुङि परस्मैपदपक्षे
अप्रैषीत् अप्रैष्टाम् अप्रैषुः अप्रैषीः अप्रैष्टम् अप्रैष्ट अप्रैषम् अप्रैष्व अप्रैष्म। आत्मनेपदपक्षे अप्रेष्ट अप्रेषादाम् अप्रेषत अप्रेष्ठाः अप्रेषाधाम् अप्रेष्ठम् अप्रेषी अप्रेष्वहि अप्रेष्महि। लृङि परस्मैपदपक्षे अप्रेष्यत् अप्रेष्यताम् अप्रेष्यन् अप्रेष्यः अप्रेष्यतम् अप्रेष्यत अप्रेष्यम् अप्रेष्याव अप्रेष्याम। आत्मनेपदपक्षे अप्रेष्यत अप्रेष्येताम् अप्रेष्यन्त अप्रेष्यथाः अप्रेष्येताम् अप्रेष्यध्वम् अप्रेष्ये अप्रेष्यावहि अप्रेष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे धातुः भवति शीञपाके पाकार्थकः वर्तते। अस्य रूपाणि न दत्तानि, पूर्वदेव न प्राक्तनधातुवदेव भविष्यन्ति अतः कृत्वा, परन्तु वयं वदामः सकर्मकः पाकार्थकः। तत्र लटि परस्मैपदे रूपाणि कथयामः। क्षीणाति क्षीणीतः क्षीणन्ति क्षीणासि क्षीणीतः क्षीणीथ क्षीणामि क्षीणीवः क्षीणीमः। ईहल्यकोः इत्यस्य तत्र निमित्तानि बुद्धौ संस्थापनीयानि। आत्मनेपदपक्षे क्षीणीते क्षीणाते क्षीणते क्षीणीषे क्षीणाथे क्षीणिध्वे क्षीणे क्षीणीवहे क्षीणीमहे। ततः लिटि सत्यं लिटि परस्मैपदे शिश्राय शिष्यतुः इयादेशः समर्थव्यः। शिष्युः शिश्रयिथ शिष्येथ शिष्यथुः शिष्यिथ शिष्य शिश्राय शिश्रय शिश्रीव शिश्रीम। आत्मनेपदपक्षे शिश्रिये शिश्रियाते शिश्रीरे शिश्रीषे शिश्रियाथे शिश्रीठे शिश्रिये शिश्रीवहे शिश्रीमहे शिश्रीमहे। लुटि परस्मैपदे श्रेता श्रेतारौ श्रेतारः श्रेतासि श्रेतास्थः श्रेतास्थः श्रेतास्मि श्रेतास्वः श्रेतास्मः। आत्मनेपदपक्षे श्रेता श्रेतारौ श्रेतारः श्रेतासे श्रेतासाथे श्रेताध्वे श्रेताहे श्रेतास्वहे श्रेतास्महे। ततः लृटि परस्मैपदे श्रेष्यति श्रेष्यतः श्रेष्यन्ति श्रेष्यसि श्रेष्यथः श्रेष्यथः श्रेष्यामि श्रेष्यावः श्रेष्यामः। लृटि परस्मैपदे परस्मैपदे श्रेष्यति श्रेष्यतः श्रेष्यन्ति श्रेष्यसि श्रेष्यतः श्रेष्यथः श्रेष्यामि श्रेष्यावः श्रेष्यामः। आत्मनेपदे श्रेष्यते श्रेष्येते श्रेष्यन्ते श्रेष्यसे श्रेष्येथे श्रेष्यध्वे श्रेष्ये श्रेष्यावहे श्रेष्यामहे। लोटि परस्मैपदे श्रीणातु क्षीणीतात् क्षीणीतां क्षीणन्तु क्षीणीः क्षीणीतात् क्षीणीतं क्षीणीत क्षीणानि क्षीणाव क्षीणाम। आत्मनेपदपक्षे क्षीणीतां क्षीणातां क्षीणतां क्षीणिष्व क्षीणाथां क्षीणिध्वं क्षीणै क्षीणावहै क्षीणामहै। लङि परस्मैपदपक्षे अक्षीणात् अक्षीणीताम् अक्षीणन् अक्षीणाः अक्षीणीतम् अक्षीणीत अक्षीणाम् अक्षीणीव अक्षीणीम। आत्मनेपदपक्षे अक्षीणीत अक्षीणाताम् अक्षीणत अक्षीणीथाः अक्षीणाथाम् अक्षीणीध्वम् अक्षीणी अक्षीणीवहि अक्षीणीमहि। समीचीनं। विधिनिः परस्मैपदपक्षे क्षीणीयात् क्षीणीयातां क्षीणीयुः क्षीणीयाः क्षीणीयातां क्षीणीयातं क्षीणीयात क्षीणीयां क्षीणीयाव क्षीणीयाम। आत्मनेपदपक्षे विधिलिङ्गि क्षीणीत क्षीणीयातां क्षीणीरन् क्षीणीथाः क्षीणीयाथां क्षीणीध्वं क्षीणीय क्षीणीवहि क्षीणीमहि। आशीर्लिङ्गि परस्मैपदपक्षे शीयात् शीयास्तां शीयासुः शीयाः शीयास्तं शीयास्त शीयासं शीयास्व शीयास्म। आत्मनेपदपक्षे शेषीष्ट शेषीयास्तां शेषीरन् शेषीष्ठाः शेषीयास्थां शेषीध्वं शेषीय शेषीवहि शेषीव
श्रेषीवहि श्रेषीमहि। लुङि परस्मैपदपक्षे अश्रैषीत् अश्रैष्टाम् अश्रैषुः अश्रैषम् अश्रैष्व अश्रैष्म। आत्मनेपदपक्षे अश्रेष्ठ अश्रेषादाम् अश्रेषद अश्रेष्ठाः अश्रेषाधाम् अश्रेष्ठम् अश्रेषि अश्रेष्वहि अश्रेष्महि। लृङि परस्मैपदपक्षे अश्रेष्यत् अश्रेष्यताम् अश्रेष्यन् अश्रेष्यः अश्रेष्यतम् अश्रेष्यत अश्रेष्यम् अश्रेष्याव अश्रेष्याम। आत्मनेपदपक्षे अश्रेष्यत अश्रेष्येताम् अश्रेष्यन्त अश्रेष्यथाः अश्रेष्येथाम् अश्रेष्यध्वम् अश्रेष्ये अश्रेष्यावहि अश्रेष्यामहि इति रूपाणि भवन्ति श्रियपाके इति धातोः। अग्रिमः धातुः भवति मीय हिंसायाम् इति। तत्र णत्वं स्मारयति हिनुमीना प्रमीणाति प्रमीणीतः मीनात् मिनोदीङान् लिपि च इत्येज् एज् विषये आत्वं ममौ मिम्यतुः। अस्तु अस्तु तत् क्रमशः गमिष्यामः। आदौ अस्तु णत्वविषयस्तु पूर्वं पठितः एव स्मारितः। इदानीं लटि सर्वाणि रूपाणि वदामः। आदौ परस्मैपदपक्षे मीनाति मीनीतः मीनन्ति मीनासि मीनीथः मीनीथ मीनामि मीनीवः मीनीमः। ततः आत्मनेपदपक्षे मीनीते मीनाते मीनते मीनीषे मीनाथे मीनीध्वे मीने मीनीवहे मीनीमहे। सम्यक्। लिटि परस्मैपदे व्याख्याता किमपि कथयति मीनादि मिनोदीङान् लिपि इत्येज् विषये आत्वं ममौ मिम्यतुः इति कथयति। आत्वं भवति इति सूत्रमपि पूर्वं पठितमस्ति। आत्मानन्तरं तदेव आत औनलः इति सर्वं भवति, वृद्धिः भवति। ममौ मिम्यतुः बहुवचने मिम्युः। मध्यमपुरुषस्य रूपद्वयं कथयति इड्विकल्पेन ममिथ ममाथ अथवा ममाथ ममिथ मिम्यथुः मिम्य। उत्तमपुरुषे ममौ मिम्मीव मिम्मिम। आत्मनेपदपक्षस्य एकं रूपं कथयति मिम्ये। अन्यानि रूपाणि कथं मिम्ये मिम्याते मिम्मिरे मिम्मिषे मिम्याथे मिम्मिध्वे मिम्मिध्वे विभाषेटः इति स्मर्तव्यं। मिम्ये मिम्मीवहे मिम्मीमहे। ततः माता इति लुटः एकं रूपं मूले कथयति। परस्मैपदपक्षे माता मातारौ मातारः मातासि मातास्थः मातास्थ मातास्मि मातास्वः मातास्मः। आत्मनेपदपक्षे माता मातारौ मातारः मातासे मातासाथे माताद्भे माताहे मातास्वहे मातास्महे। एवं खलु। ततः लुटः परस्मैपदपक्षे मास्यति मास्यतः मास्यन्ति मास्यसि मास्यथः मास्यथ मास्यामि मास्यावः मास्यामः। आत्मनेपदपक्षे मास्यते मास्येते मास्यन्ते मास्यसे मास्येथे मास्यध्वे मास्ये मास्यावहे मास्यामहे। ततः लोटि परस्मैपदपक्षे आम् मीनातु मीनीतात् मीनीतां मीनन्तु मीनीः मीनीः मीनीतात् मीनितं मीनित मीनानि मीनाव मीनाम। आत्मनेपदपक्षे मीनीतां मीनातां मीनतां मीनीष्व मीनाथां मीनिध्वं मीनै मीनावहै मीनामहै। लङि परस्मैपदपक्षे अमानि अमीनात् अमीनीताम् अमीनन् अमीनाः अमीनीतम् अमीनीत अमीनाम् अमीनीव अमीनीम। आत्मनेपदपक्षे अमीनीत अमीनाताम् अमीनत अमीनीथाः अमीनाथाम् अमीनीध्वम् अमीनि अमीनीवहि अमीनीमहि। सम्यक्। विधिलिङि परस्मैपदपक्षे मीनीयात्
मीनीयातां मीनीयुः मीनीयाः मीनीयातं मीनीयात मीनीयां मीनीयाव मीनीयाम आत्मनेपदपक्षे मीनीत मीनीयातां मीनीरन् मीनीथाः मीनीयाधां मीनीध्वं मीनीय मीनीवहि मीनीमहि सम्यक् आशीर्लिङ्गि परस्मै मूले किं मीयादिति एकं रूपं दत्तमस्ति खलु अस्तु आशीर्लिङ्गः एव रूपम् अस्ति तत् परस्मैपदपक्षे मीयात् मीयास्तां मीयासुः मीयाः मीयास्तं मीयास्त मीयासं मीयास्म मीयास्म आत्मनेपदपक्षे मूले रूपं दत्तमस्ति मासीष्ट मासीष्ट मासीयास्तां मासीरन् नैव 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 सत्यं आशीर्लिङ्गे आत्मनेपदपक्षे सम्यक् मध्यमपुरुषे मासीष्ठाः मासीयास्थां मासीध्वं मासीय मासीवहि मासीमहि ततः लुङ् लकारे परस्मैपदपक्षरूपं दत्तमस्ति अमासीत् अमासिष्टाम् इति रूपद्वयं दत्तमस्ति अमासीत् अमासिष्टाम् अमासिषुः अमासीः अमासिष्टम् अमासिष्ट अमासिषम् अमासिष्व अमासिष्म आत्मनेपदपक्षे अमास्त अमासाताम् अमासत अमास्थाः अमासाथाम् अमाध्वम् अमासि अमास्वहि अमास्महि ततः लृङ्लकारे परस्मैपदपक्षे अमास्यत् अमास्यताम् अमास्यन् अमास्यः अमास्यतम् अमास्यत अमास्यम् अमास्याव अमास्याम आत्मनेपदपक्षे अमास्यत अमास्येताम् अमास्यन्त अमास्यथाः अमास्येथाम् अमास्यध्वम् अमास्ये अमास्यावहि अमास्यामहि इति इमानि रूपाणि भवन्ति ततः अग्रिमं धातुम् अधुना पठामः शिञ्बन्धने तस्य सिनाति सिनीते सिषाय शिष्ये सेता इत्यादीनि रूपाणि मूले दत्तानि सन्ति वयं क्रमशः वदामः लटि परस्मैपदे सिनाति सिनीतः सिनन्ति सिनासि सिनीथः सिनीथ सिनामि सिनीवः सिनीमः एवं खलु बन्धनार्थे सकर्मकश्च धातुः अयम् आत्मनेपदपक्षे लटि सिनीते सिनीते सिनाते नैव सिनीते सिनाते सिनाते सिनते सिनीषे सिनाथे सिनीध्वे सिने सिनीवहे सिनीमहे परस्मैपदपक्षे सिषाय शिष्यतुः शिष्युः सिषेथ सिषय्यथ शिष्यथुः शिष्य सिषाय शिषय शिष्यिव शिष्यिम षत्वादिकमपि स्मर्तव्यम् लठि आत्मनेपदपक्षे शिष्ये शिष्याते शिष्यिरे शिष्यिषे शिष्याथे शिष्यिड्भे शिष्यिद्भे शिष्ये शिष्यिवहे शिष्यिमहे ततः लुटि परस्मैपदपक्षे सेता सेतारौ सेतारः सेतासि सेतास्थः सेतास्थ सेतास्मि सेतास्वः सेतास्मः आत्मनेपदपक्षे सेता सेतारौ सेतारः सेतासे सेतासाथे सेताद्भे सेताहे सेतास्वहे सेतास्महे लृटि परस्मैपदपक्षे शेष्यति शेष्यतः शेष्यन्ति शेष्यसि शेष्यत्थः शेष्यथा शेष्यामि शेष्यावः शेष्यामः आत्मनेपदपक्षे शेष्यते शेष्येते शेष्यन्ते शेष्यसे शेष्येथे शेष्यद्भे शेष्ये शेष्यावहे शेष्यामहे लोटि परस्मैपदपक्षे सिनातु सिनातु सिनीतात् सिनीतां सिनन्तु सिनीतात् सिनीः सिनीः सिनीतात् सिनीतं सिनीत सिनानि सिनाव सिनाम आत्मनेपदपक्षे सिनीतां सिनातां सिनतां सिनीष्व सिनाथां सिनीध्वं सिनै सिनावहै सिनामहै लङि परस्मैपदपक्षे असिनात् असिना असिनीताम् असिनन् असिनाः असिनीतम् असिनीत असिनाम् असिनीव असिनीम आत्मनेपदपक्षे असिनीत असिनीता असिनाताम् असिनत असिनत असिनीथाः असिनाथाम् असिनीध्वम्
असिनि असिनीवहि असिनीमहि परस्मैपदपक्षे विधिनी परस्मैपदपक्षे सिनीयात् सिनीयातां सिनीयुः सिनीयाः सिनीयातं सिनीयात सिनीयां सिनीयाव सिनीयाम आत्मनेपदपक्षे सिनीत सिनीयातां सिनीरन् सिनीथाः सिनीयाथां सिनीध्वं सिनीय सिनीवहि सिनीमहि आशीर्लिङ्गे परस्मैपदपक्षे सीयात् सीयास्तां सीयासुः सीयाः सीयास्तं सीयास्त सीयासं सीयास्व सीयास्म आत्मनेपदपक्षे शेषीष्ट शेषीयास्तां शेषीरन् शेषीष्ठाः शेषीयास्तां शेषीध्वं शेषीय शेषीवहि शेषीमहि लङि परस्मैपदपक्षे असैषीत् असैष्टाम् असैषुः असैषीः असैष्टम् असैष्ट असैषम् असैष्व असैष्म आत्मनेपदपक्षे अशेष्ट अशेषाताम् अशेषत अशेष्ठाः अशेषाथाम् अशेष्ध्वम् अशेषी अशेष्वहि अशेष्महि लृङि परस्मैपदपक्षे अशेष्यत् अशेष्यताम् अशेष्यन् अशेष्यः अशेष्यतम् अशेष्यत अशेष्यम् अशेष्याव अशेष्याम आत्मनेपदपक्षे अशेष्यत अशेष्येताम् अशेष्यन्त अशेष्यथाः अशेष्येताम् अशेष्यध्वम् अशेष्ये अशेष्यावहि अशेष्यामहि इति इमानि रूपाणि भवन्ति। इदानीम् अग्रे धातुः भवति स्कुञ् आप्रवणे आप्रवणार्थकः अयं धातुः भवति। आप्रवणं नाम कूर्दनम् अथवा ऊर्ध्वं प्रति उत्थापनं। तत्र लट आरभ्य एव विकल्पः वक्ष्यते विकरणप्रत्ययोः अतस्तदर्थं सूत्रम् आरभ्यते। सूत्रं भवति एवं स्तन्भू स्तुन्भू स्कन्भू स्कुन्भू स्कुम्भश्नुश्च। सम्यक्। तृतीयाध्यायस्य प्रथमपादस्य द्व्यशीतितम् इदं सूत्रं भवति। तत्र स्तन्भू स्तुन्भू स्कन्भू स्कुन्भू स्कुम्भ्यः इति पञ्चमे विभक्तेः बहुवचनान्तं प्रथमं पदं भवति। श्नुः इति द्वितीयं पदं भवति। च इति अव्ययपदं भवति। प्रथमपदस्य विग्रहः इत्थं कर्तव्यः। स्तन्भुश्च स्तुन्भुश्च स्कन्भुश्च स्कुन्भुश्च स्कुञ्च स्तन्भू स्तुन्भू स्कन्भू स्कुन्भू स्कुञः तेभ्यः स्तन्भू स्तुन्भू स्कुन्भू स्कन्भू स्कुन्भू स्कुञ्भ्यः इतरेतरयोगद्वन्द्वः भवति। व्याख्यात्र इदं सूत्रं न व्याख्यातम्। अस्तु भवतु नाम। प्रकृते क्रियादिभ्यश्ना इत्यतः श्ना कर्तरि शप् इत्यतः कर्तरि सार्वधातुके यक् इत्यतः सार्वधातुके इति च अनुवर्तते। समीचीनं। ततः प्रकृते सूत्रार्थः द्रष्टव्यः। चात्ष्ण शेषपूर्णेन सूत्रं व्याख्यातं वर्तते। नाम कर्तृर्थे सार्वधातुके परतः स्तन्भू स्तुन्भू स्कन्भू स्कुन्भू एवं स्कुञ् किञ्च स्कुञ् इत्येतेभ्यः धातुभ्यः श्नु प्रत्ययो भवति। श्ना इत्यपि पक्षे भवति इति सूत्रस्यास्य अर्थः। परन्तु कदा कर्तृर्थे सार्वधातुके प्रत्यये परतः इत्यपि स्मर्तव्यम्। अथ सार्वधातुकलकारस्थः एव अयं विषयः न तु आर्धधातुकलकारस्थः इत्यपि स्मर्तव्यम्। अस्तु। तत्र मूले स्कुनोति स्कुनुते स्कुनोतीति श्नोः पक्षे खलु। स्कुनुते इति आत्मनेपदे श्नोः पक्षे। स्कुनाति इति श्नः पक्षे नाम श्ना इति प्रत्ययस्य पक्षे
परस्मैपदे आत्मनेपदे स्कुनीते इति च रूपं भवति। अतः सर्वाणि रूपाणि क्रमशः वदामः। आदौ श्नोः पक्षे वदामः। स्कुनोति, स्कुनुतः, स्कुन्वन्ति, स्कुनोषि, स्कुनुतः, स्कुनुथ, स्कुनोमि, स्कुनुवः, स्कुनुमः। श्नः पक्षे स्कुनाति, स्कुनीतः, स्कुनन्ति, स्कुनासि, स्कुनीथः, स्कुनीथ, स्कुनामि, स्कुनीवः, स्कुनीमः। आत्मनेपदपक्षे आत्मनेपदे श्नोः पक्षे स्कुनुते, स्कुन्वाते, स्कुन्वते, स्कुनुषे, स्कुन्वाथे, स्कुनुद्धे, स्कुन्वे, स्कुनुवहे, स्कुन्वहे, स्कुनुमहे, स्कुन्महे। लोपश्चास्यान्यदर्शयामोः इति पूर्वं पठितं तदपि स्मर्तव्यम्। अस्तु, इदानीम् आत्मनेपदे एव श्नः पक्षे स्कुनीते, स्कुनाते, स्कुनते, स्कुनीषे, स्कुनाथे, स्कुनीध्वे, स्कुने, स्कुनीवहे, स्कुनीमहे इति लटः एतावन्ति रूपाणि अत्र भवन्ति। एवं खलु? षट्त्रिंशतः अपि अधिकानि रूपाणि सन्ति लट्लकारे, परस्मैपदे, आत्मनेपदे च आहत्य। लिटः रूपं मूले प्रदत्तमस्ति। चुस्काव इति परस्मैपदे, चुस्कुवे इति आत्मनेपदे, आत्मनेपदपक्षे। अस्तु, तर्हि परस्मैपदे आदौ वदामः। अत्र श्नोः प्रसङ्गः नास्ति। अस्तु, चुस्काव, चुस्कुवतुः, चुस्कुबुः, चुस्कोथ, चुस्कविथ विकल्पेन इट्, चुस्कुवथुः, चुस्कुव, चुस्काव, चुस्कव, चुस्कुविव, चुस्कुविम। आत्मनेपदपक्षे चुस्कुवे, चुस्कुवाते, चुस्कुविरे, चुस्कुविषे, चुस्कुवाथे, चुस्कुविड्भे, चुस्कुविद्भे, चुस्कुवे, चुस्कुविवहे, चुस्कुविमहे। लुटः मूले रूपं दत्तमस्ति स्कोता। स्कोता, स्कोतारौ, स्कोतारः, स्कोतासि, स्कोतास्थः, स्कोतास्थ, स्कोतास्मि, स्कोतास्वः, स्कोतास्मः। आत्मनेपदपक्षे स्कोता, स्कोतारौ, स्कोतारः, स्कोतासे, स्कोतासाथे, स्कोताद्भे, स्कोताहे, स्कोतास्वहे, स्कोतास्महे। लृटि परस्मैपदे स्कोष्यति, स्कोष्यतः, स्कोष्यन्ति, स्कोष्यसि, स्कोष्यत्थः, स्कोष्यथः, स्कोष्यामि, स्कोष्यावः, स्कोष्यामः। आत्मनेपदपक्षे स्कोष्यते, स्कोष्येते, स्कोष्यन्ते, स्कोष्यसे, स्कोष्येथे, स्कोष्यध्वे, स्कोष्ये, स्कोष्यावहे, स्कोष्यामहे। एवं खलु? ततः लोटि परस्मैपदपक्षे अधुना कर्तृर्थसार्वधातुक लकारप्रसङ्गः इति कृत्वा विकल्पेन रूपाणि, नाम श्नोः पक्षे रूपाणि, तदनन्तरं श्नः पक्षे रूपाणि। आदौ श्नोः पक्षे वदामः। स्कुनुतात्, नैव, स्कुनोतु, स्कुनुतात्, स्कुनुतां, स्कुन्वन्तु, स्कुनु, स्कुनुतात्, स्कुनुतं, स्कुनुत, स्कुनवानि, स्कुनवाव, स्कुनवाम। श्नः पक्षे स्कुनातु, स्कुनीतात्, स्कुनीतां, स्कुनन्तु, स्कुनीः, स्कुनीतात्, स्कुनीतं, स्कुनीत, स्कुनानि, स्कुनाव, स्कुनाम। सम्यक्। इति श्नोः इति परस्मैपदे। आत्मनेपदे श्नोः पक्षे तत्र स्कुनुतात्, नैव, स्कुनुतां, स्कुन्वातां, स्कुन्वतां,
स्कुनुष्व स्कुन्वाथां स्कुनुध्वं स्कुनवै स्कुनवावहै स्कुनवामहै। आत्मनेपदपक्षे स्कुनीतात् स्कुनातां स्कुनतां स्कुनीष्व क्षन्तव्य आत्मनेपदे एव श्नः पक्षे मध्यमपुरुषे वदामि स्कुनीष्व स्कुनाथां स्कुनीध्वं स्कुनै स्कुनावहै स्कुनामहै इति एवं रूपाणि भवन्ति। ततः अग्रे लङि परस्मैपदे श्नोः पक्षे अस्कुनोत् अस्कुनुताम् अस्कुन्वन् अस्कुनोः अस्कुनुतम् अस्कुनुत अस्कुनवम् अस्कुन्व अस्कुनुव अस्कुन्व अस्कुनुम अस्कुन्म लोपश्च किं तद् लोपश्चास्यान्यत्रस्यां मोहो इति। अस्तु श्नः पक्षे परस्मैपदे अस्कुनात् अस्कुनीताम् अस्कुनन् अस्कुनाः अस्कुनीतम् अस्कुनीत अस्कुनाम् अस्कुनीव अस्कुनीम। आत्मनेपदे श्नोः पक्षे अस्कुनत अस्कुन्वाताम् अस्कुनुत अस्कुन्वाताम् अस्कुन्वत अस्कुनुथाः अस्कुन्वाथाम् अस्कुनुध्वम् अस्कुन्वि अस्कुन्वहि अस्कुनुवहि अस्कुन्वहि अस्कुनुमहि अस्कुन्महि। श्नः पक्षे अस्कुनीत अस्कुनाताम् अस्कुनत अस्कुनीथाः अस्कुनाथाम् अस्कुनीध्वम् अस्कुनि अस्कुनीवहि अस्कुनीमहि इति लङि। विधिलिङि परस्मैपदे श्नोः पक्षे स्कुनुयात् स्कुनुयातां स्कुनुयुः स्कुनुयाः स्कुनुयातं स्कुनुयात स्कुनुयां स्कुनुयाव स्कुनुयाम। सम्यक्। ततः श्नः पक्षे स्कुनीयात् स्कुनीयातां स्कुनीयुः स्कुनीयाः स्कुनीयातं स्कुनीयात स्कुनीयां स्कुनीयाव स्कुनीयाम। आत्मनेपदपक्षे आत्मनेपदे श्नोः पक्षे विधिलिङि स्कुन्वीत स्कुन्वीयातां स्कुन्वीरन् स्कुन्वीथाः स्कुन्वीयाथां स्कुन्वीध्वं स्कुन्वीय स्कुन्वीवहि स्कुन्वीमहि। श्नः पक्षे स्कुनीत स्कुनीयातां स्कुनीरन् स्कुनीथाः स्कुनीयाथां स्कुनीध्वं स्कुनीय स्कुनीवहि स्कुनीमहि। अग्रे अधुना श्नोः प्रसङ्गः नास्ति। अस्तु आशीर्लिङि परस्मैपदपक्षे स्कूयात् स्कूयास्तां स्कूयासुः स्कूयाः स्कूयास्तं स्कूयास्त स्कूयासं स्कूयास्व स्कूयास्म। आत्मनेपदपक्षे स्कोशीष्ट स्कोशीयास्तां स्कोशीरन् स्कोशीष्ठाः स्कोशीयास्थां स्कोशीध्वं स्कोशीय स्कोशीवहि स्कोशीमहि। ततः लुङि मूले अस्कौषीत् इति परस्मैपदे अस्कौष्ट इति आत्मनेपदे च रूपम् उक्तं वर्तते। अस्तु परस्मैपदरूपाणि आदौ वदामः। अस्कौषीत् अस्कौष्टाम् अस्कौषुः अस्कौषीः अस्कौष्टम् अस्कौष्ट अस्कौषम् अस्कौष्व अस्कौष्म। आत्मनेपदपक्षे अस्कोष्ट अस्कोषाताम् अस्कोषत अस्कोष्ठाः अस्कोषाथाम् अस्कोष्ठम् अस्कोषी अस्कोष्वहि अस्कोष्महि। समीचीनम्। ततः लृङि परस्मैपदपक्षे अस्कोष्यत् अस्कोष्यताम् अस्कोष्यन् अस्कोष्यः अस्कोष्यतम् अस्कोष्यत अस्कोष्यम् अस्कोष्याव अस्कोष्याम। आत्मनेपदपक्षे अस्कोष्यत अस्कोष्येताम् अस्कोष्यन्त अस्कोष्यथाः अस्कोष्येथाम् अस्कोष्यध्वम् अस्कोष्ये अस्कोष्यावहि अस्कोष्यामहि। इमानि रूपाणि भवन्ति। व्याख्याता कथयति सौत्रा इति मूले उक्तं
तन्भ्वादयश्चत्वारः सौत्राः न सूत्रे पठिताः नोपधाः इत्यपि ज्ञेयं व्याख्यातः कथयति मूले कथयति सर्वे रोधनार्थाः इत्येके माधवस्तु प्रथमतृतीयौ स्तम्भार्थौ द्वितीयो निष्कोषणार्थश्चतुर्थः धारणार्थ इत्याह माधवः सर्वे परस्मैपदिनः एते सर्वेपि परस्मैपदिनः सन्ति एवं खलु अतः तत्र कथयति नलोपः व्याख्याता अपि अत्र कथयन्नस्ति किम् अनिदिताम् इत्यनेन इति भावः विष्टभ्नोति स्तब्ध इत्यस्य वर्तते विष्टभ्नोति विष्टभ्नाति स्तम्भेः इति षत्वं पूर्वम् इदं सूत्रं पठितमस्ति भ्वादौ अवष्टभ्नोति अवष्टभ्नाति कथयति अवाचालम्बनाविदूत्ययोः इति षत्वम् इदमपि सूत्रं पूर्वमेव पठितं वर्तते अवतष्टम्भ कथयति स्थादिष्वाभ्यासेन चाभ्यासति षत्वम् इत्यपि सूत्रं पूर्वं पठितम् अस्ति सम्यक् कथयति जृस्तम्भु इत्यङ्वा व्यष्टभत् इति व्यष्टम्भीत् इति प्राक्सितादव्यवायेऽपि इति षत्वं सम्यक् अस्तु इति षत्वसहितम् इति षत्वविशेषसहितान् कांश्चन विचारान् अत्र उक्तवान् ग्रन्थकारः तत्र वि इति उपसर्गपूर्वकतया सम्यक् वयं तु तावत् अत्र सर्वाणि रूपाणि क्रमशः कथयिष्यामः सामान्येन नाम षत्वविचारराहित्येन तत्र आम् लट्लकारे श्नोः पक्षे परस्मैपदे स्तभ्नोति स्तभ्नुतः स्तभ्नुवन्ति स्तभ्नोषि स्तभ्नुथः स्तभ्नुथ स्तभ्नोमि स्तभ्नुवः स्तभ्नुमः आत्मनेपदपक्षे स्तभ्नाति स्तभ्नीतः क्षन्तव्यः श्नः पक्षे परस्मैपदे एव श्नः पक्षे स्तभ्नाति स्तभ्नीतः स्तभ्नन्ति स्तभ्नासि स्तभ्नीथः स्तभ्नीथ स्तभ्नामि स्तभ्नीवः स्तभ्नीमः इति परस्मैपदपक्षे रूपाणि इमानि भवन्ति इदानीम् आम् परन्तु सत्यं सर्वेपि परस्मैपदिनः इत्युक्तं खलु अतः पक्षे रूपाणि न सन्ति अस्तु लिटि वदामः तस्तम्भः तस्तम्भतुः नाम तदेव एतद् अभ्यासकार्यादिकं कृत्वा तस्तम्भः तस्तम्भतुः तस्तम्भुः तस्तम्भितः तस्तम्भतुः तस्तम्भः तस्तम्भः तस्तम्भिव तस्तम्भिम लुटि स्तम्भधा स्तम्भधारौ स्तम्भधारः स्तम्भधासि स्तम्भधास्थः स्तम्भधास्थ स्तम्भधास्मि स्तम्भधास्वः स्तम्भधास्मः लिटि स्तम्स्यति स्तम्स्यतः स्तम्स्यन्ति स्तम्स्यसि स्तम्स्यथः स्तम्स्यथः स्तम्स्यामि स्तम्स्यावः स्तम्स्यामः लोटि श्नोः पक्षे स्तभ्नोतु स्तभ्नुतात् स्तभ्नुवन्तु स्तभ्नुहि स्तभ्नुतात् स्तभ्नुतं स्तभ्नुतः स्तभ्नवानि स्तभ्नवाव स्तभ्नवाम श्नः पक्षे स्तभ्नातु स्तभ्नीतात् स्तभ्नीतां स्तभ्नन्तु स्तभ्ना स्तभ्ना कथं तत्र श्नः पक्षे स्तभ्नात स्तभ्नीतात स्तभ्नाहि स्तभ्नीतात स्तभ्नीतं स्तभ्नीत स्तभ्नानि स्तभ्नाव स्तभ्नाम लङः श्नोः पक्षे अस्तभ्नोत् अस्तभ्नुताम् अस्तभ्नुवन् अस्तभ्नोः अस्तभ्नुतं अस्तभ्नुत
अस्तब्नवम् अस्तब्नुव अस्तब्नुम। श्नः पक्षे अस्तब्नात् अस्तब्नीताम् अस्तब्नन् अस्तब्नाः अस्तब्नीतम् अस्तब्नीत अस्तब्नाम् अस्तब्नीव अस्तब्नीम। विधिलिङ्गे श्नोः पक्षे स्तब्नुयात् स्तब्नुयातां स्तब्नुयुः स्तब्नुयाः स्तब्नुयातं स्तब्नुयात स्तब्नुयां स्तब्नुयाव स्तब्नुयाम। श्नः पक्षे स्तब्नीयात् स्तब्नीयातां स्तब्नीयुः स्तब्नीयाः स्तब्नीयातं स्तब्नीयात स्तब्नीयां स्तब्नीयाव स्तब्नीयाम। ततः आशीर्लिङ् स्तभ्याः स्तभ्यास्तां स्तभ्यासुः स्तभ्याः स्तभ्यास्तं स्तभ्यास्त स्तभ्यासं स्तभ्यासु स्तभ्यास्म। लुङि अस्तांसीत् अस्तांब्धाम् अस्तांप्सुः अस्तांप्सीः अस्तांब्धम् अस्तांब्ध अस्तांप्सम् अस्तांप्स्व अस्तांप्स्म। लृङि अस्तंस्यत् अस्तंस्यताम् अस्तंस्यन् अस्तंस्यः अस्तंस्यतम् अस्तंस्यत अस्तंस्यम् अस्तंस्याव अस्तंस्याम इति इमानि रूपाणि स्तम्भः इति धातोः भवन्ति। अग्रे अग्रिमधातुम् आदाय सौत्रं धातुमादाय रूपाणि वदिष्यामः। अद्यतनपाठः तावदत्रैव उपसंह्रियते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र क्रियादिप्रकरणस्यास्य प्रथमः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।